मत्तूरु ग्रामः न केवलं संस्कृतग्रामः इति मम अभिप्रायः। संस्कृतग्रामः इति प्रसिद्धः 1992 आरभ्य। तत्पूर्वमपि मत्तूरुग्रामस्य विशेष इतिहासः अस्ति। वयम् अत्र ये विद्यमानाः एकस्मिन् ग्रामे सामान्यतः प्रतिग्रामेषु एकवर्गजनः बाहुल्येन भवन्ति। ते तु तस्य ग्रामस्य सुखदुःखे भागिनः भवन्ति। तेषां कौशल्यं तेषां सामर्थ्यं तदनुगुणं तस्य ग्रामः तेषां ग्रामः इति विख्यातः भवति सामान्यतः। वयम् अत्र विद्यमानाः जनाः भिन्नभिन्नजनाः स्मः। तथापि संकोटै इति तमिळ्नाडु केरला बार्डर् मर्यादा सीमा प्रदेशतः 1,000 वर्षपूर्वं नाचारम्मा इति एका माता, तस्याः नेतृत्वे वयं ततः अत्र आगताः कर्नाटकं। तत्र कावेरी नदीतीरे, हेमावती नदीतीरे, तुङ्गा नदीतीरे एवं भिन्नभिन्नप्रदेशे वासं कृतवन्तः। समग्रे विश्वे इदानीं 2010 मध्ये विश्वसङ्केतिसम्मेलनमिति कृतं। तदा सर्वत्र अस्माभिः सम्पर्कः कृतः। आहत्य वयम् इदानीं 35,000 जनाः स्युः इति एकं तत्र ऊहा। सामान्यतः पूर्वम् अस्माकं वेदाध्ययनं, शास्त्राध्ययनं, संस्कृताध्ययनम् एतदेव जीवनं। शास्त्ररक्षणार्थम् अध्ययनं। तेन वृत्ति किमर्थं कल्पयितुम् इति न। उदरपोषणार्थं कृषिकार्यं। कृषिमध्ये अपि तेषां बहु नियमः आसन्। ते एतत् न कुर्वन्तः आसन्। व्रीहि इत्यादिकं केवलं पूगं, कदली, अनन्तरम् एतत् नारिकेलम् एतादृशं। तत्र खननम् इत्यादिकम् अधिकं न करणीयं, कर्षणम् इत्यादिकं कार्यं न कुर्वन्ति स्म अस्माकं पूर्वजाः। इदानीं तथा नास्ति। तेषां वेदाध्ययनम् इत्यादिकं, वेदपठनं, वेदघोषम् इत्यादिकं श्रुत्वा कृष्णदेवरायस्य अग्रिमराजा एतद् ग्रामं दानरूपेण दत्तवान्। मत्तूरु होसहळ्ळि इति ग्रामद्वयं दानरूपेण दत्तवान्। स्वातन्त्र्यात् पूर्वम् अस्माकं किञ्चित् प्रिविलेजेस् प्राशस्त्यमासीत्। इत्युक्ते वयमेव इतः सर्वमपि करं सर्वं स्वीकृत्य तत्र प्रायः 12% वा किमपि सर्वकारस्य दातव्यमासीत्। अवशिष्टम् अत्रैव व्यवस्था, एक प्यारलल् गवर्नमेण्ट् इव एतस्य। तस्य सः यत् कृतवान्, शासनमपि अस्ति, यत् दत्तवान् तत् 20-100 भागः कृतः। अग्निहोत्रिणः ये सन्ति, पूर्णं वेदाध्ययनं ये कृतवन्तः सन्ति, एतां तेषाम् अनुगुणं तेषाम् एकैकवृत्तिः इति। एकवृत्ति इत्युक्ते एतावत् कृषिभूमिः, एतावत् शुष्कभूमिः, एतावत् अरण्यम् इत्यादिकं तद् रूपेण दत्तवन्तः। तत्र किञ्चित् तस्य अस्तित्वमपि आसीत् वृत्ति इति। अनन्तरं स्वातन्त्र्यानन्तरं तत्सर्वं गतम्, इदानीं नास्ति। अतः अनन्तरं कार्यं कष्टमिति कारणतः केचन बहिः पठितुम् इत्यादिकमपि गतवन्तः। सामान्यतः अध्यापकवृत्तिम् आरम्भे सर्वे स्वीकृत्य कार्यं कृतवन्तः। B.Ed इत्यादिकं कृत्वा, BSc B.Ed एवम्। इदानीं तु तत्र इंजिनियरिङ्ग् इत्यादिकं पठित्वा बहवः साफ्ट्वेर् इंजिनियर्स् रूपेण बहिः कार्यं कुर्वन्तः सन्ति। तथापि ग्रामद्वयम् आहत्य 1,500 साफ्ट्वेर् इंजिनियर्स् लभ्यन्ते अत्र ग्रामद्वये। सर्वेपि तदेव उद्योगं कुर्वन्तः सन्ति इति न। केवलं ज्येष्ठाः वेदाध्ययनं कृतवन्तः इति न। अद्य प्रायः भार्गवं भवति दृष्टवती। तादृशाः युवकाः अपि केवलं वेदस्य रक्षणार्थं, वेदरक्षणम् इत्युक्ते प्रथमं स्वकीयशाखारक्षणं करणीयम्, अवकाशः लभ्यते चेत् अन्यशाखाभ्यासः करणीयः इति अस्ति। अत्र कृष्णयजुर्वेदस्य
तैत्तरीयशाखा अत्र अस्ति। तस्य रक्षणार्थम् इदानीमपि ग्रामे 30 जनाः पूर्णवेदाध्ययनं कृतवन्तः तादृशाः युवकाः मिलन्ति। एतत् ग्रामस्य कार्यं। कृष्णयजुर्वेदस्य कृष्णयजुर्वेदशाखा तैत्तरीयशाखा तत्र। इदानीं तु जीवनस्य शैली एतद् भिन्ना अभवत्, व्यत्यासः भवति इति कारणतः अन्य उद्योगमपि कुर्वन्तः सन्ति। केचन वाणिज्यं कुर्वन्ति, अनन्तरं भिन्नभिन्न उद्योगार्थं गतवन्तः, MBA कृतवन्तः, एतादृशमपि अस्ति। तस्मिन् मार्गे वैदिकमार्गेपि भारते, समग्रे भारते भिन्नभिन्नप्रदेशं गत्वा भिन्नभिन्नयज्ञादिकं कारयितुमपि गतवन्तः। तदपि अस्ति, द्वयमपि अस्ति ग्रामे। ग्रामस्य वैशिष्ट्यम् इत्युक्ते वयं सर्वकारस्य सहायम् अपेक्षां कुर्मः इति न, सर्वकारस्य धनं किमपि नागतमिति कारणतः कार्यं नास्ति इत्यपि न, आगच्छति चेत् तस्य मास्तु इत्यपि न। सर्वकारेण धनं नागतमिति कारणतः ग्रामस्य कार्यं किमपि स्थगितं नाभवत्। तदागतं स्वीकरोतु, नागच्छति वयमेव कुर्मः इति। उदाहरणमेकं वदामि। अत्र अस्माकम् एकः तडागः अस्ति, 96,100 एकर् तस्य विस्तीर्णं। तत् पूर्णं एते अवकरेण पूर्णमासीत्। तत् निष्कासनीयमिति इदानीं 20-30 वर्षात् पूर्वं सर्वकारेण योजना कृता, परन्तु किञ्चित् ते निष्कासितवन्तः, बहु व्ययः अभवत्, न शक्यते इति त्यक्तवन्तः। अस्माकं ग्रामस्थाः वयं सर्वेपि मिलित्वा अस्माकम् अनुमतिं ददातु, तत्र पूर्णं भूत्वा अनन्तरं जलं गच्छति, गत्वा नदीं गच्छति, वृष्टिकाले वयं तत् कार्यं कुर्मः, ततः तेन सह वयं नदीं प्रेषयामः, अनुमतिं ददातु इति। अनुमतिं दत्तवन्तः। वयं सर्वेपि ग्रामस्थाः सर्वेपि मिलित्वा मासत्रयं जले स्थित्वा कार्यं कृतवन्तः, सेवाकार्यम्। अनन्तरं सर्वकारेण किञ्चित् धनम् आगतं, तत् अभवत्, परन्तु पूर्णम् एकवारम् एतद् इदानीं पुनः पूरितमस्ति तेन, तत्सर्वम् अवकरः तद् वदति सस्यानि इत्यादिकं। किन्तु सर्वकारः किमपि न करोति वा? इदानीं सर्वकारस्य किञ्चित् अनुमतिः इत्यादिकं बहु कष्टसाध्यं। पूर्वं किञ्चित् सुलभेन दत्तवन्तः, इदानीं किञ्चित् तथा कर्तुं कष्टम्। अतः प्रयत्नं कुर्वन्तः स्मः। अनुमतिः आवश्यकी किल प्रथमं, तत् वयं स्वयं कर्तुं शक्नुमः, परन्तु अनुमतिः आवश्यकी। एतादृशजीवनसन्दर्भे सामान्यतः पण्डिताः संस्कृतेन व्यवहारं, कुत्र यज्ञादिकं प्रचलति, अन्य भिन्नभिन्नधार्मिककार्यं प्रचलति, तत्र ज्येष्ठाः संस्कृतेन व्यवहरन्ति स्म। अहं स्मरामि, मम ज्येष्ठपितृव्यः एकवारं शृङ्गेरी श्रीचरणाः सन्ति, तेन सह मामपि नीतवान्। तत्र गत्वा तेन सह मम ज्येष्ठपितृव्यः संस्कृतेन सम्भाषणं कृतवान्। इदानीं सामान्यतः 50 वर्षात् पूर्वम् अहं स्मरामि। तदा मम आश्चर्यम् अभवत्, मम ज्येष्ठपितृव्यः संस्कृतेन सम्भाषणं करोति किल इति गौरवमपि अभवत्। परन्तु तादृशः पण्डितः यदा समयः भवति तदा मात्रं कुर्वन्तः आसन्। 1981 मध्ये संस्कृतभारतीद्वारा संस्कृतसम्भाषण आन्दोलनम् आरब्धं बेङ्गळूरुनगरे। तदा 1982 फेब्रवरी मासे कृष्णशास्त्री महोदय अत्र आगत्य, चमु कृष्णशास्त्री अत्र आगत्य सम्भाषणशिबिरत्रयं चालितवान्। सम्भाषणशिबिरद्वयं मत्तूरु ग्रामे, एकं पार्श्वे नद्याः तस्मिन् तटे अस्ति होसहळ्ळि ग्रामः इति। प्रातः 7:30तः 9:30पर्यन्तं युवकानां, सायङ्काले 5:00तः 7:00पर्यन्तं मातॄणां, रात्रौ 9:00तः 11:00पर्यन्तं होसहळ्ळि ग्रामे सर्वान् मिलित्वा। किमर्थम् अत्र सर्वे संस्कृतं जानाति खलु, किमर्थं सम्भाषणशिबिरम् आवश्यकता नास्ति? पूर्वं तदेव वदामि, तत्पूर्वं पण्डिताः वदन्तः आसन्, परन्तु अस्माकम् अत्र स्थानीय एका भाषा अस्ति, सङ्केति इति। सङ्केति इति तमिळु, तमिळ् कन्नड मिलित्वा एकं भाषा इति न। मूलतः तमिळ्,
उच्चारणं किञ्चित् मलयाळस्य प्रभावः अस्ति, अत्र आगताः इति कारणतः कन्नडप्रभावः अस्ति, संस्कृत अध्ययनं कुर्मः इति कारणतः संस्कृत प्रभावः अस्ति तस्य, सर्वं मिश्रमं, परन्तु साहित्यं नास्ति, केवलं भाषा अस्ति। भाषा अस्ति, परन्तु भाषाद्वारा एका सङ्केती संस्कृतिः अस्ति। एका भाषा पृष्ठतः एका संस्कृतिः भवति, अतः सङ्केती भाषा पृष्ठतः अपि एका संस्कृतिः अस्ति, सङ्केती संस्कृतिः। अतः वयं तस्याः रक्षणमपि करणीयम्। अधुना अपि चलति वा महोदय? आमाम्, अस्माकं मातृभाषा सा एव, संस्कृतं सम्पर्कभाषा, मातृभाषा सा एव। तदेव 1982 मध्ये कृष्णशास्त्रीमहोदय यदा सम्भाषणशिबिरं चालितवान्, तत्र शताधिकजनाः एवं मादृशाः, इत्युक्ते मम तदा 25 वर्षीयः, मादृशाः ममापि कनीयः इतोपि, सर्वेपि संस्कृतेन व्यवहारस्य आरम्भं कृतवन्तः। तस्य समारोहसमारम्भः अभवत्। तस्मिन् समारम्भे पेजावरमठाधीशाः विश्वेशतीर्थपादाः आगताः। सः आगत्य ग्रामस्य वातावरणं, तत्र तस्य आगमनम् इतः उडुपितः आगमनसमये शिवमोग्गा गत्वा एवम् आगन्तव्यम्, अर्धघण्टा विलम्बः भवति इति कारणतः ततः तीर्थहल्लिमार्गे तत्र नद्याः तस्मिन् पार्श्वे अवतार्य ततः उडुपेन आनीतवन्तः। उडुपा इत्युक्ते लघुनौका इव, तत्र वृत्ताकारं भवति। तद् स्वागतं कर्तुं नदी दृष्टवती किल, सोपाने सर्वेपि प्रातःकालः एकवारं चिन्तयतु, 7:30 सर्वे पूर्णं स्नानादिकं कृत्वा शुभ्रवेषेण तत्र आगत्य उपविष्टवन्तः। इतोपि किञ्चित् दूरे यदा उडुपः आसीत् तदा इतः उपनिषद् वेदघोषस्य आरम्भः अभवत्। तत् श्रुत्वा सः स्थितवान् तत्रैव उडुपे। अस्माकं भयम् अभवत्, यदा कदापि तथैव अवतरति वा इति। आगतम् अनुक्षणमेव सः लङ्घनं कृतवान् तटस्य उपरि। वातावरणम् इत्यादिकं दृष्ट्वा तस्य आशीर्वचनसन्दर्भे एषः ग्रामः संस्कृतग्रामः भवतु इति अस्माकं पुरतः एकं लक्ष्यं स्थापितवान्। तावता कालेन संस्कृतभारत्याः प्रयत्नेन संस्कृतसम्भाषणव्यक्तयः निर्मिताः, कुत्रचित् संस्कृतसम्भाषणगृहाणि आसन्। अतः अग्रिमं किम्? अतः एषः ग्रामः, अत्र सामर्थ्यमस्ति, भवन्तः एतत् ग्रामं संस्कृतग्रामं कुर्वन्तु इति सः उक्तवान्। तदारभ्य वयं कुर्वन्तः स्मः। परन्तु संस्कृतग्रामः इत्युक्ते किम् इति प्रश्नः। संस्कृतेन सम्भाषणं करणीयम् इति एकं लक्षणम्, अन्यमपि लक्षणानि सन्ति। अत्र बहवः आगताः संस्कृतेन सम्भाषणं सर्वे सर्वदा कुर्वन्ति इति न, परन्तु अधिकांशजनाः संस्कृतं जानन्ति, सम्पर्कभाषारूपेण भवती कर्तुं शक्नोति। अधिकांशजनाः आगताः यद्यपि संस्कृतेन पूर्णतया संस्कृतेन सम्भाषणं नास्ति चेदपि एतस्मिन् ग्रामे वैशिष्ट्यमस्ति, भिन्नता अस्ति। भारतदेशे एतादृशग्रामाः विरलाः इति तैः उक्तं। वयं तु जले स्मः मीनाः, वयं न जानीमः। केचन उक्तवन्तः अत्र आगत्य अत्र पुरोहितानां गृहस्य पुरतः भवत्या कृतवन्तः किल, तत्र मार्गमध्ये वयं स्थितवन्तः, कोऽपि आगतवान्, आगत्य तत्र स्थित्वा प्रदक्षिणं कर्तुम् आरम्भं कृतवान्। अस्माकं भयम् अभवत्, किं तस्य शिरः भ्रमति वा इति। प्रदक्षिणं कृत्वा नमस्कारं कृतवान्। अनन्तरं किमिति पृष्टवन्तः, नास्ति, अत्र किञ्चित् तरङ्गः अस्ति, वैब्रेशन् अस्ति, सात्विक वैब्रेशन् अस्ति इति। तादृश अनुभवः तेषां। केचन आगच्छन्ति अत्र सम्भाषणं संस्कृतग्रामं द्रष्टुमिति, नदीतटं गत्वा उपविशन्ति, तत्र उपविश्य तथैव गच्छन्ति, अन्यत् सम्भाषणमपि न कुर्वन्ति। एतादृशं तेषाम् अनुभवः। किमर्थमित्युक्ते 800 वर्षतः आरभ्य वेदाध्ययनं, वेदपारायणं, भजनं, गृहे गृहे शालिग्रामस्य पूजा, गृहे अग्निहोत्रं, गायत्रीजपं, भिन्नभिन्नधार्मिककार्याणि, प्रति एकादशी तथैव एतस्मिन् मध्ये भजनम्। अद्य रात्रौ एकादशी मध्ये तत्र भजनं भवति, तत्र राममन्दिरे नदीतटे अस्ति, तत् स्वीकर्तुं शक्नुवन्ति, भजनं कुर्वन्ति। एतत् 800 वर्षतः एवमस्ति। अनन्तरं तस्य वचनम् अधिकृत्य, लक्ष्यम् इति स्वीकृत्य वयं संस्कृतभारती सहायेन
वयम् अत्र कार्यम् आरम्भं कृतवन्तः। पूर्णप्रमेण संस्कृतेन सर्वे सम्भाषणं कुर्वन्ति वा न, परन्तु तावता कालेन 1982 मध्ये परिस्थितिः कथमासीत्, संस्कृतस्य विषये आक्षेपत्रयमासीत्। संस्कृतभाषा कठिनभाषा, संस्कृतभाषा वर्गीयभाषा, संस्कृतभाषा मृतभाषा इति। परन्तु तस्य उत्तरं कथं? वर्गीयभाषा सर्वे वदन्ति चेत् वर्गीयभाषा न भवति। कठिनभाषा ते श्लोकान् श्रुतवन्तः, अन्यत् किमपि श्रुतवन्तः, वेदस्य मन्त्रान् श्रुतवन्तः, देवालयेषु अर्थः न भवति, अतः कठिनमिति सहजतया उक्तवन्तः। परन्तु यदा भवती गृहम् आगच्छति, आगच्छतु, भवत्याः नाम किं, काफ़ी आवश्यकं वा, जलं ददामि वा, भोजनम् अभवत् वा, तस्मिन् सन्दर्भे यदि वयं सम्भाषणं कुर्मः तस्यापि अवगमनम् अभवत्, अतः सरलमिति। मृतभाषा तु संस्कृतेन सम्भाषणं करोति चेदेव, संस्कृतभाषा मृतभाषा न इति तेलुगुभाषया कन्नडभाषया वयं भाषणम् एकघण्टा कुर्मः चेत् तद् आक्षेपः नापगच्छति। संस्कृतेन व्यवहारः करणीयः। एवम् आक्षेपत्रयम् उत्तरम् एकमेव, संस्कृतेन सम्भाषणं। तद् अस्माकं पुरतः आसीत्। समग्रे देशे संस्कृतं नास्ति इति आसीत्। तदा भवदृश्याः अत्र आगत्य माध्यमजनाः साहाय्यं कृतवन्तः, प्रचारं कृतवन्तः। अत्र एकः संस्कृतग्रामः, पेजावर् महोदयः संस्कृतग्रामः भवतु इति उक्तवान्, परन्तु माध्यमं किं कृतं, संस्कृतग्रामः इति प्रचारः कृतः। तेन अस्माकं ग्रामस्य स्थितिः का वा भवतु, परन्तु संस्कृतस्य स्थितिः उत्तमा अभवत्। संस्कृतं नास्ति इति वदन्तः आसन्। इदानीं समग्रे विश्वे संस्कृतं नास्ति इति वदति चेत् मास्तु, तत्र एकः ग्रामः अस्ति, संस्कृतग्रामः, संस्कृतं तत्र अस्ति इति। न केवलम् अस्माकं ग्रामः, भारते भिन्नभिन्नग्रामाः प्रयत्नं कुर्वन्तः सन्ति। 7-8 ग्रामाः संस्कृतग्रामाः इदानीमिति प्रसिद्धाः। हिमाचलप्रदेशे, मध्यप्रदेशे झिरी इति ग्रामः, मोहद् इति ग्रामः हिमाचलप्रदेशे अस्ति, अस्सां समीपे एकः ग्रामः। एवं प्रयत्नं कुर्वन्तः सन्ति, परन्तु प्रथमः ग्रामः संस्कृतग्रामः इति उद्घोषितः भवतु इति उद्घोषितः एषः ग्रामः। तदारभ्य वयं कार्यं कुर्वन्तः स्मः। अत्र तेन प्रयत्नेन शालायां ये पठन्ति तेषां शिशुः ये अड्मिशन् भवति, प्रवेशः भवति, तदा आरभ्य 7मकक्षापर्यन्तम् अनिवार्यरूपेण संस्कृतं पाठयामः। माध्यमं न, संस्कृत एका भाषा। अतः अस्माकं शालायां ये पठन्ति छात्राः ते सर्वेपि संस्कृतमस्ति, एका भाषा अस्ति इति जानन्ति। यदा तेषाम् उत्साहः भवति, आसक्तिः भवति, तदा पठन्ति। एवं संस्कृतग्रामस्य विषये अहं यद् ज्ञातवान् तद् उपस्थापितवान्।